श्री गुरुभ्यो नमः। हरि ओम। श्री परमगुरुभ्यो नमः। हरि ओम। श्रीमदानंदतीर्थ भगवत्पादाचार्येभ्यो नमः। अथ श्री रामकृतं श्री नृसिंह पंचामृतस्तोत्रम्। अहोबिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौषीत् कमलापतिम्। गोविंद केशव जनार्दन वासुदेव विश्वेश विश्वमधुसूदन विश्वरूप श्रीपद्मनाभ पुरुषोत्तम पुष्कराक्ष नारायणाच्युत नृसिंह नमो नमस्ते। देवाः समस्ताः खलु योगि मुख्याः गंधर्व विद्याधर किन्नरश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतिं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि। ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुतां पतिश्च चन्द्रार्कवाय्वग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि। स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि। इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि। साधु सद्धिति तं प्रोचुः देवा ऋषिगणैः सगम्। देवावूचुः राघवेण कृतं स्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः। इति श्रीनृसिंहपञ्चामृतस्तोत्रं समाप्तं। श्रीकृष्णार्पणमस्तु।